श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्। ॐ श्रीमहागणपतये नमः। च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीरञ्च मे लयश्च वरदञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे श्रीनञ्च मे। ॐ शान्तिः शान्तिः शान्तिः। शम्भवे नमः। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यवपुतो दयिषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यातयिषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरापापकाशिनी प्रजानस्तनुवासन्तमया गिरिशन्ताभिचाकशीः यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रदाङ्कुरमाहिगुं सेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगत यक्ष्मकुं सुमना असते अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषके महेहिस्तु सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अर्णवुदवभ्रुः सुमङ्गलः ये चैमागुं रुद्राभितो दिक्षुश्रुताः सहस्रशो वेशागुं हेडयीमहे असव्यो सर्पदिनीलग्रीवो विलोहितः उदैनं गोपा अदृषन्नदृषन्नुदहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेधुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो गरन्नमः प्रमुञ्च धन्वनस्तमुभयोरात्रियोर्ज्याम् याश्च देहस्तैषवः पराता भगवोपप अवदत्यधनस्त्वहं सहस्राक्षसते शुधे विषीदशल्यानां मुखा शिवो नः सुमना भव विद्यन्तनः कपर्दिनो विशल्यो बाणवाहुम् उत अनेषन्नस्येषव आभुरस्य निषङ्गसिः या देहे दुर्मेधुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो जगिषुधिस्तवारे अस्मिन्निधे हितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमस्तस्मिञ्जराय तुषीमते पथीनां पतये नमो नमो वभृषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीदिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगदां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायोषधीनां पतये नमो नमो उच्चैर्घोषा तत्त्वनां पतये नमः। नमः सहवानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुबाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते तायूनां पतये नमो नमो नितेरण्यानां पतये नमो नमः स्त्रिगाभिभ्यो दिगागुं सद्भ्यो मुष्कतां पतये नमो नमो शिवभ्यो नक्तञ्जरभ्यः प्रकृन्तानां पतये नमो नमो उष्णीषिणे गिरिचराय कुलञ्चानां
प्रजापतये नमो नमः ईशुमभ्यो धन्वाभ्यश्चमो नमो नमः आतन्वानेभ्यः प्रतिदानेभ्यश्चमो नमो नमः आयत्तभ्यो विसजभ्यश्चमो नमो नमोऽस्यभ्यो विद्यभ्यश्चमो नमो नमः आसीनेभ्यश्च यानेभ्यश्चमो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्चमो नमो नमस्तिष्ठद्भ्यो धामभ्यश्चमो नमो नमः सभाभ्यः सभापतिभ्यश्चमो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्चमो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्चमो नमो नमः उगणाभ्यस्तबृंहतेभ्यश्चमो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्चमो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्चमो नमो नमो गणेभ्यो गणपतिभ्यश्चमो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चमो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्चमो नमो नमो रथेभ्यो रथेभ्यश्चमो नमो नमो रथेभ्यो रथपतिभ्यश्चमो नमो नमः सेनाभ्यः सेनानिभ्यश्चमो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्चमो नमो नमस्तक्षभ्यो अर्चकारेभ्यश्चमो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चमो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्चमो नमो नमः ईशकृभ्यो धन्वकृभ्यश्चमो नमो नमः मृगयुभ्यश्वनिभ्यश्चमो नमो नमः ईशभ्यश्वनिभ्यश्चमो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः प्रवर्धिने च व्युक्तकेशाय च नमः सहस्राक्षाय च सतधन्वने च नमो गिरिशाय च शपिविष्टाय च नमो मेरुष्टमाय चेषुमते च नमो हृत्साय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवेदाजिराय च नमः शीघ्रियाय च शीर्भ्याय च नमः ऊर्जाय च वत्सन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मध्यमाय लाभगल्भाय च नमो निभ्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च अश्रथाय च नमः शूराय च वभिन्दले च नमो वर्मिने च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे च प्रमृढाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुधिमते च नमस्तीक्ष्णे च वेतायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्स्याय च नमः काट्याय च नेत्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वश्याय च भष्याय च नमो मेध्याय च विद्युत्याय च नमः ईभ्याय च दत्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः स्थाम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाड्याय च नमः षष्ट्याय च फेन्याय च नमः सिगत्याय च प्रभात्याय च नमः ईरिण्याय च प्रपथ्याय च नमः किशुधिलाय च क्षयनाय च नमः कवर्धिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च ज्येष्ठ्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोक्याय च लप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्याय च वर्णषद्याय च नमो बहुरमाणाय च विघ्नते च नमः आक्षिरते च प्रक्षिरते च नमो वह्किलिकेभ्यो देवानागुंहृतयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आणविहतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहित येषाम् पुरुषाणामेषाम् पशूनाम् माभेर्मा रोमो येषाम् किञ्चनाममुते या ते रुद्रशिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तजानो मृडजीवसे इमागुं रुद्राय तपसे कवर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्रमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् गानो रुद्रोतनामये स्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्जयोश्च मुराय च पिता ततश्यामतवरुद्रः प्रणीतौ मानो महान्तमुतमानोऽर्भगम् मानवक्षन्तमुतमानवक्षितम् मानो वधेः पितरम् मोदमातरम् प्रियामानस्तनुवो रुद्ररीरुषः मानस्तोकेतनये मान आयुषमानो गोषुमानो अश्वेषरीरुषः वीरान्मानो रुद्रभामितो वधेर्हविष्पन्तो नमसा विधेमते आरात्ते गोघ्नमुतपोरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाजनाधिजदेव ब्रूह्यथा जनः शर्मयच्छद्विबर्हाः
श्रुतङ्गत्तसुतञ्जुवानं मृगन्न भीमोपहत्नमुग्रं राजरुद्रे रुद्रस्तवानो अन्यन्ते अस्मन्यपवन्तु सेनाः परिणारुद्रस्य हेतुर्नक्तपरित्रेढस्य दुर्मदिरघायोः अवस्थिरामकवद्भ्यस्तमश्वमेध्वस्तोकायतनयाय मृडय शिवतमशिवनः सुमना भव परमे वृक्षायुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रतागिः विगिरितविलोहित नमस्तेऽस्तु भगवः यास्ते सहस्रहुं हेतयोऽन्यमस्मन्यपबन्धुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् तेषां सहस्रयोजने वधन्वानि जन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्रिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाश्रिकण्ठादिवगुं रुद्रा उपश्रुताः ये वृक्षेषु सस्मिञ्चरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः प्रवर्धिनः ये अन्येषु विविध्यन्ति पात्रेषु विपतो जनान् ये पथां पथिरक्षयैलवृदायव्युधः ये तीर्थानि प्रचरन्ति शृगावन्तो निषङ्गिनः ये एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दक्षिणादश प्रतीचीर्दशोदीचीर्दशो ध्वास्तेभ्यो नमस्ते नो मृडयन्तु वेदं दृष्मो यश्च नोद्वेष्टितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवबन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुयो वोषधीषु यो रुद्रो विश्वाभवनावेष तस्मै रुद्राय नमोऽस्तु तमुष्टिः यस्य शस्य धन्वा यो विश्वस्य क्षयादवेषजस्य समः विक्ष्वामहे सौमनसाय रुद्रं नमो भर्देवमसूरन्दवस्य अयं मे हस्तो भगावानयं मे भगावत्तरः अयं मे विश्वभेषजोऽयं शिवाभिवर्षणः एते सहस्रमयितं पाशां मृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो।